श्री गुरुचरणारविन्दाभ्यां श्रीरामचन्द्रपरब्रह्मणे संग्रहेण पुनश्चर्वण विषये इदानीं सादृश्यस्य प्रतिकृता अस्ति वा नास्ति इति किञ्चित् चिन्तयामः। सादृश्यं नाम समत्वम् अन्येन तुल्यता इति सर्वेपि समानार्थकः सिद्धाः भवन्ति। सादृश्यं उपमानप्रमाणमूलं भवति, उपमालङ्कारमूलं भवति। तद् भिन्नत्वे सति तद्यत् भूयोदर्ममुक्तं सादृश्यं दर्शयामि। यदा वदामः चन्द्रसदृशं मुखं, चन्द्रमुखं, चन्द्रमुखी इत्युक्ते चन्द्रैव मुखं यस्य सा इति वदामः। समानधर्मित्वेन सादृश्यं, समानधर्मत्वं कुत्र विभिन्नयोः प्राप्यते। चन्द्रः अन्यत् मुखं अन्यत्, चन्द्रः अन्यः मुखम् अन्यत्, विभिन्न पदार्थयोः सादृश्यम् आह्लादकरत्वं नाम सादृश्यं वर्तते। तदेव सादृश्यं, समानत्वं वर्तते तदेव सादृश्यं भवति। समानधर्मित्वं तत्र सादृश्यं भवति। गोत्वं नित्यम् अश्वत्वमपि नित्यम्, एवम् उभयं नित्येपि, एवम् उभयोः समानधर्मित्वं सादृश्यं। सादृश्यं सप्तपदार्थभिन्नः पदार्थः, तस्य द्रव्ये वा गुणे वा कर्मसामान्यविशेषसमवाय अभयेषु वा अन्तर्भावः न भवति। यदा न सामान्ये समानधर्मत्वात् सादृश्यस्य अन्तर्भावः वा इति चेत् न। गोत्व आश्रयोः नित्यत्वं सादृश्यं सामान्य उपरि विद्यमानत्वात् सादृश्यम् अतिरिक्तः पदार्थः। सामान्य इतरवृत्तित्वे सति सामान्यवद्वृत्तित्वात् इति पूर्वपक्षः। सामान्य अंतर्भावः न भवति, यथा गोत्वाश्रयोः नित्यत्वं वर्तते, किन्तु सामान्य उपरि अपि सादृश्यस्य किञ्चित् विशेषः अस्ति। चन्द्रः अन्यत् मुखम् अन्यत्, तदापि द्वयोः आह्लादकरम् इति उभयोः मध्ये एकः समानः धर्मः वर्तते। अत्र यत्र नित्यम् इत्युक्ते अपि गोत्वं नित्यम् अश्वत्वं नित्यम् इत्युक्ते सामान्य उपरि सादृश्यं किञ्चित् उत्तमत्वात् सः सादृश्यम् इति न कथ्यते। अतः सादृश्यः अतिरिक्तः पदार्थः एव इति पूर्वपक्षम् आसीत्। नैयायिकाः ते तु तत्र कदापि न अङ्गीकुर्वन्ति। तेषां तद् भिन्नत्वे सति तद्गतभूयोधर्मवत्वम् इति लक्षणत्वात् ते नाङ्गीकुर्वन्ति। यदा चन्द्रमेव वदनम् इत्यत्र चन्द्रवदनयोः भिन्नत्वे सति, चन्द्रः अन्यत् वदनम् अन्यत्, भिन्नत्वे सति भिन्नपदार्थयोः भिन्नत्वे सति आह्लादकत्वं नाम सामान्यधर्मम् उभयत्र वर्तते, चन्द्रे अपि वर्तते मुखे अपि वर्तते। अत एव ग्रन्थकारेण उक्तं तद् भिन्नत्वे सति तद्यथा भूयोधर्मवत्वम्। सादृश्यं क्वचित् सामान्यरूपं भवति, क्वचित् उपाधिरूपं भवति, किन्तु अतिरिक्तपदार्थेन सादृश्यं नाङ्गीकुर्वन्ति नैयायिकाः। जातिभागकाः इति विषये वयं पश्यामः। व्यक्तेरभेदस्तुल्यत्वं शङ्करोत्थानवस्थितिः रूपहानिः असम्बन्धः जातिबाधकसन् इति तार्किकः। सामान्यस्य लक्षणम् उक्तमेव, नित्यत्वे सति अनेकसमवेतत्वम् इति सामान्यस्य लक्षणम् उक्तं सामान्यमेव। तथा च भूतत्वमूर्तत्वादौ सामान्यस्थितिः व्याप्तिः भवेत् इति आशङ्कायाम्। यत्र जातिदो बाधकदोषाः न वर्तन्ते तत्रैव सामान्यम् इति वदति ग्रन्थकारः। प्रसङ्गवशात् जातिबाधकाः के इति षड्विधाः जातिबाधकाः अत्र उच्यते। व्यक्तेः अभेदमिति एकः, तुल्यत्वमिति अन्यत्, शङ्करः इति, अनवस्थितिः इति, रूपहानिः असम्बन्धः इति षड्विधाः जातिबाधकाः। व्यक्तेः अभेदः, व्यक्तेः अभेदः इत्युक्ते एकस्मिन्नेव वस्तुनि व्याप्तः धर्मः न सामान्यम्। एकस्मिन्नेव उदाहरणं पश्यामः, आकाशकालदिक् सर्वे वर्तन्ते खलु। आकाशत्वं कालत्वं दिक्त्वम् इति वदामः चेत् तत्र जातिः न भवति, यतः एकमात्रव्यक्तिर्व्याप्तम्। अनेकसमवेतत्वम् इति लक्षणे एव कथितं खलु, अत्र पुनः उच्यते, किन्तु तेनैव बुध्यते एकव्यक्तिनिष्ठा जातिः कदा न भवति। यदा आकाशत्वस्य आश्रयः कः, सः एकः एव, तदैव काले अपि दिशि अपि एवमेव।
कालदिशोः पूर्वापराधी भूतभविष्यादि व्यवहारः वर्तते खलु इति संशयः भवेत् किन्तु तत्तु औपाधिकमेव इति अस्माभिः पठितमेव अतः तत्रापि व्यक्तेः अभेदत्वात् एकव्यक्तित्वात् आकाशे काले दिशि च जातिः न भवति इति द्वितीयः तुल्यत्वं नाम तुल्यव्यक्तिवृत्तित्वम् यदि नाममात्रेण एव भेदः भवति यदा वयं वदामः घटः इति वदामः कुम्भम् इति वदामः कलशः इति वदामः सर्वेपि यद्यपि वदामः भिन्नशब्दाः तत्र उच्यन्ते किन्तु तुल्यव्यक्तिवृत्तित्वं तत्र अस्ति ययोः धर्मयोः आश्रयाः समानाः अर्थात् अन्योन अनतिरिक्तं न्यूनमपि नास्ति अतिरिक्तमपि नास्ति ययोः परापरभेदः नास्ति तयोः जातिभेदः नास्ति घटत्वजातिः वर्तते किन्तु घटत्वजातिः अन्यते कलशत्वजातिः अन्यते कुम्भत्वजातिः अन्यते इति न वर्तते तत् तयोः जातिभेदः नास्ति इति यदा कुम्भः घटः कलशः त्रयः अपि समानार्थकाः शब्दाः एव खलु स्वतः भिन्नकालत्वात् भिन्नाय घटत्वजातिः वर्तते तस्य समनियतं यत् कलशत्वं वा कुम्भत्वं वा तुल्यत्वम् उच्यते तेषां जातिभेदः नास्ति अन्यजातिः अन्यजातिः जातिभेदः अन्यजातिः इति कदापि न भवति तत्र शङ्करः इति तृतीयः परस्पर अत्यन्ताभाव समानाधिकरणः कर्मयोः एकत्र यदा समावेशः भवति तत्र शङ्करः दोषः उच्यते तदा तदीय तेजो वायुवाकाशेषु भूतत्वं वर्तते पञ्चभूताः खलु पृथिव्यां तेजो वायु मनस्सु मूर्तत्वं वर्तते एवं स्थिते मूर्तत्व अभावति आकाशे भूतत्वं वर्तते भूतत्व अभावति मनसि मूर्तत्वं वर्तते किन्तु इमे भूतत्व मूर्तत्व धर्मे पृथिव्यां तेजो वायुषु वर्तेते तत्र ते धर्मे न सामान्य परस्पर अत्यन्त अभावे सन्ति तत्र ते धर्मे सामान्य जातिरूपेण न व्यवहरन्ति सामान्यम् इत्युक्ते जातिरूपेण अनवस्था इति अनवस्था इत्युक्ते सत्ता अस्ति द्रव्यत्वम् अस्ति गुणत्वम् अस्ति कर्मत्वम् अस्ति पृथिवीत्वम् अस्ति जलत्वम् अस्ति रूपत्वम् अस्ति इति सामान्यरूपेण यानि स्थितानि सामान्यत्वं तत्र अनवस्था दोषात् न जातिः क्लुप्त वस्तु सजातीय वस्तु परंपरा कल्पना एव अनवस्था इति उच्यते इति द्रव्ये यदा द्रव्यत्वजातिः भवति तयोः केषु द्रव्यत्वेषु द्रव्यत्वजातिः पुनः द्रव्यत्वे द्रव्यत्वजातिः इति तत्र अन्तः सीमा न भवति तदेव अनवस्था इति दोषः अस्ति अतः तत्र जातिः न भवति रूपहानिः इत्युक्ते सामान्यभिन्नः विशेषः विशेषः सामान्यभिन्नः तत्र समवेतं विशेषत्वं विशेषं किं करोति विशेषः स्वस्य इतरेभ्यः व्यावर्तकः स्वयमपि व्यावर्तकः भवति तत्र अतएव परमाणवः इतरेभ्यः व्यावर्तन्ते यदि विशेषत्वे जातिस्वीकार्ये स्वरूपस्यैव हानिः स्यात् विशेषस्य स्वरूपस्यैव हानिः भवति अतः तत्र रूपहानिः जातिपातकः विशेषे जातिः न भवति असम्बन्धः इति षष्ठमः प्रतियोगिता अनियोगिता अन्यतर संबंधेन समवायः असंबंधः इति उदाहरणं द्रव्ये जातिः समवायेन तिष्ठति यदि तत्र समवायत्वम् इति जातिरूपेण वदामः तत्रापि समवायत्वस्य समवायसम्बन्धेनैव स्थितिः भवति समवाये अपरसमवायस्य सम्भवः भवति वा इति चेत् न भवति द्रव्यगुणकर्मणां समवायप्रतियोगित्वं समवाय अनियोगित्वं त्यक्तमेव भवति तदा गुणाः वर्तन्ते चेत् गुणाः समवायेन वर्तन्ते अतः समवायस्य प्रतियोगिनः भवन्ति जातिमन्तः भवन्ति ते अतः समवायस्य अनियोगिनः अपि भवति तदेव द्रव्येषु क्रिया वर्तते इति कारणात् समवायप्रतियोगितावती सैव क्रिया जातिमती इति कारणात् समवायस्य अनियोगितावती अपि भवति सामान्ये समवायप्रतियोगिता अस्ति इति कारणात् जातिं कल्पितुं शक्यते तत्र असम्बन्धः इति वयं वक्तुं न शक्नुमः किन्तु तत्र अनवस्थादोषः तत्र स्यात् समवाय अभावयोः समवायेन वृत्तिता अधिकरणेन नास्ति तयोः
समवाय प्रतियोगित्व समवाय अनियोगित्व अन्यतरत् न वर्तते समवाये अपि न वर्तते अभावे अपि न वर्तते इति कारणात् तत्र समवाये च अभावे च न जातिः एतदेव असम्बद्धः इति उदाहरणः। धन्यवादाः।